नमस्ते दहन स्नेहितरे दारिद्र्यदहनगणपतिस्तोत्र सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदभयप्रदं गृहीतपाशमङ्कुशं वरप्रदभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीठिनं प्रपुल्लवारिजासनं भजामिननं प्रफुल्लवारिजासनं भजामि सिन्दुराननं किरीट आरकुण्डलं प्रदी प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकं किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टिकं प्रभातसूर्यसुन्दर पङ्कजम् सरत्नहे मनुपुर प्रशोभिता कृपङ्कजम् सुवर्णदण्डमण्डित सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणा प्रमोदितं कवीन्द्रचित्तरञ्जकम् षडक्षरस्वरूपिणम् भजे गजेन्द्ररूपिणम् षडक्षरस्वरूपिणम् भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितां विरूपलोचनस्तुतिं गिरीशदर्शने चया समार्पितम् य निरन्तरं सुरासुरै सुपुत्र वामलोचनय महामकेष्टमिष्टकर्मनुभजामि तुन्दिलम् निरन्तरं सुरासुरै सुपुत्र वामलोचनय महामुकेष्टमिष्ट मदुकलुब्धचलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रबोधकर्णचालकम् अनन्यभक्तिमाननं प्रचण्डमोक्तिदायकं नमामि नित्यमादरे यकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशु स्तोत्रं स्तोत्रं पटेदेतदस्रमादरा देकदन्तवरप्रसादा इति श्रीमच्छङ्कराचार्यविरचितं स्तोत्रं सम्पू ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವೀಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು